ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तो ष्टूयमानोऽप्यगुणमभिभृजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् अभिविधौ भाव इनुण् इति सूत्रम् अस्माभिः पठितम्। अभिविधौ गम्यमाने अभिविध्यर्थे गम्यमाने भावे इनुण् इति प्रत्ययः भवति। ततः सान्राविणमिति लक्ष्यस्य साधनाय तत्र इनुणन्तात् अणप्रत्ययविधायकं सूत्रम् अणिनुणः इति पठितम्। इनुणन्तात् प्रातिपदिकात् स्त्रियाम् अण स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। स्त्रियाम् इति न तत्र अयं प्रत्ययः भवति तावदेव। ततः इनण्यनपत्ये इत्यनेन प्राप्तस्य टिलोपस्य वारणम् अर्थात् प्रकृतिभावः सानुराविणम् इति उदाहरणम् अस्माभिः साधितम्। तदनन्तरम् आक्रोशे वन्योर्ग्रहः इति अग्रिमं सूत्रं पठितम्। तत्र अवनि एतयोः ग्रहेर्घञ् स्यात् शापे इति अर्थः दृष्टः। अवग्राहस्ते भूयात् अभिभवः इत्यर्थः, निग्राहस्ते भूयात् बाध इत्यर्थः, आक्रोशे किम् अवग्रहः पदस्य छेदः पदस्य इत्यर्थः, निग्रहश्चोरस्य निरोधश्चोरस्य इत्यर्थः इति उदाहरणप्रत्युदाहरणपूर्वकतया अस्माभिः विमर्शः कृतः। ततः अग्रे सूत्रं पठितं प्रेलिप्सायाम् इति। प्रे उपपदे ग्रहधातोः लिप्सायां गम्यमानायाम् अकर्तरिकारके भावे च घञ् इति प्रत्ययः भवति। पात्रप्रग्राहेण चरति भिक्षुः। लिप्सार्थः यदि न तर्हि पात्रप्रग्रहः इति प्रत्युदाहरणं दृष्टं। ततः परौ यज्ञे इति पठितं। तत्र परि इति उपपदे सति तत्र ग्रहधातोः घञ् प्रत्ययः भवति। परिग्राहः इति साधितं। स्फ्येन वेदे स्वीकरणं परिग्राहः इति। उत्तरः परिग्राहः इत्यस्य अर्थः उक्तः। व्याख्यायाञ्च विस्तरेण दृष्टः। ततः नौवृधान्ये इति अग्रिमं सूत्रम् अस्माभिः पठितम्। तत्रोक्तं वृ इति लुप्तपञ्चमीकं भवति। तर्हि नि इति उपपदे सति वृ इति धातोः धान्यार्थे गम्यमाने घञ् इति प्रत्ययः भवति। नीवाराः धान्ये किं निवरा कन्या। तिन्विषयेऽपि बाहुलकादप् भवति। प्रवरा सेना प्रवरा गौरितिवत् एवञ्च स्त्रीलिङ्गोऽपि इत्युक्तम्। ततः उदिश्रैत् यौति पूद्रुवः इति अग्रिमं सूत्रं पठितं। तत्र उद् इति उपपदे सति श्रीधातोः युधातोः पूधातोः द्रुधातोश्च घञ् प्रत्ययः भवति। उच्छ्रायः उद्यावः उत्पावः उद्रावः इमानि उदाहरणानि साधितानि। ततः तत्र उक्तं कथं पतनान्ताः समुच्छ्रयाः इति बाहुलकात् इति उक्तम्।
ततः विभाषाञिरुक्लुबोः इति अग्रिमं सूत्रमस्माभिः पठितं। तत्र आङि उपपदे रु अपि च प्लु आभ्यां धातुभ्यां विकल्पेन घञ् भवति। आरावः, आरवः, आप्लावः, आप्लवः इति रूपद्वयं साधितं। ततः अवेग्रहो वर्षप्रतिबन्धे इति अग्रिमं सूत्रं पठितं। तत्र अव इति उपपदे सति ग्रहधातोः घञ् प्रत्ययः विभाषा भवति वर्षस्य प्रतिबन्धार्थे गम्यमाने। देवस्य अवग्रहः, अवग्राहः, देवकर्तृकम् अवर्षणमित्यर्थः। वर्षप्रतिबन्धे किम् अवग्रहः पदस्य इति तत्र दलकृत्यपूर्वकतया अस्माभिः विमर्शः कृतः। ततः प्रेवणिजाम् इति अग्रिमं सूत्रं पठितं। तत्र प्र इति उपपदे सति ग्रहधातोः घञ् विकल्पेन भवति वणिजान् सम्बन्धी चेत् प्रत्ययार्थः। तुलासूत्रमिति यावत् तुलाप्रग्राहेण चरति, तुलाप्रग्रहेण विकल्पेन घञा रूपद्वयं दृष्टं। ततः रश्मौ च इति सूत्रं पठितं। तत्र रश्म्यर्थे नाम गतसूत्रेण यदुक्तं तत्र रश्म्यर्थे अपि प्र इति उपसर्गपूर्वकतया ग्रहधातोः घञ् विकल्पः भवति इति भावः। प्रग्रहः, प्रग्राहः इति उदाहरणद्वयं दृष्टम्। नियन्त्रकं, नियन्त्रकविशेषः इति अर्थे। अस्तु, ततः वृणोतेराच्छादने इति अग्रिमं सूत्रं पठितं। तत्र वृणोतेः आच्छादनार्थे गम्यमाने प्र इति उपपदे सति घञ् इति प्रत्ययः विकल्पेन भवति प्रवारः, प्रवरः इति उदाहरणद्वयं साधितं। ततः परौ भुवो वज्ञाने इति अग्रिमं सूत्रं पठितं। परि इति उपपदे सति भू इति धातोः अवज्ञानार्थकात् धातोः अवज्ञानार्थे गम्यमाने नाम अभिभवार्थे तिरस्कारार्थे गम्यमाने घञ् इति प्रत्ययः विकल्पेन भवति परिभावः, परिभवः इति पठितम्। अवज्ञानं यत्र तु न भवति तत्र तु भवनम् इत्येव भवति। सर्वतो भवनं परिभवः इति तत्र पठितं। ततः अग्रे सूत्रं पठितम् एरच्। तत्र इवर्णान्ताद् धातोः अचिति प्रत्ययः भवति चयः, जयः इति उदाहरणद्वयं तत्र साधितम्। अस्य च अपवादाः बहवः पूर्वम् अस्माभिः पठिताः, सुपठिताः। तत्र वार्तिकमपि एकं पठितं। भयादीनाम् उपसङ्ख्यानं नपुंसकेक्तादिनिवृत्त्यर्थं। नपुंसकेक्तादीनां पठिष्यमाणानां निवृत्त्यर्थं भयादीनाम् अत्र अचः उपसङ्ख्यानं कर्तव्यम्। अपूर्व एवायम् अच इति च व्याख्यादौ अस्माभिः स्पष्टीकृतम्। भयं, वर्षम् इति उदाहरणद्वयं तत्र दृष्टम्। इति तत्र एतावन्ति सूत्राणि गते पाठे अस्माभिः पठितानि। ततः गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। एरच् इवर्णान्ताद् धातोः अच् स्यात् भावे अकर्तरिचकारके इत्यर्थः। घञपवादः भयादीनामिति भयादीनां सिद्धयेभिः प्रवृत्ति धातुभ्यः अच् प्रत्ययोपसङ्ख्यानमित्यर्थः। ननु एरच् इत्येव सिद्धे भयग्रहणं व्यर्थम् इत्यत आह। नपुंसके क्तादिनिवृत्त्यर्थमिति आदिना ल्युडादिसङ्ग्रहः। अन्यथा परत्वात् क्तादयः स्युः। वासरूपविधिस्तु नात्र भवति। अपवादत्वाभावादिति भावः। वर्षमिति अत्र नपुंसके क्तल्युडादिबाधित्वा अच् अपूर्वो विधीयते। वर्षमित्यत्र अच् अपूर्वः विधीयते। पूर्वं तु भि इत्यत्र तु क्तादीनां बाधनाय विधीयते इत्युक्तम्। अस्तु, एतावत्पर्यन्तः व्याख्याभागः गते पाठे अस्माभिः पठितः। अधुना तावत् तत्र अस्माकं क्रमे
आम् गतपाठः एषः सप्तमः पाठः अस्य उत्तरकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे अष्टम एष पाठः उत्तरकृदन्तप्रकरणस्यास्य आरब्धः भवति। तत्र अग्रिमं सूत्रं मूले व्याख्यायां च दृश्यते। रुदोरपु इति सूत्रस्य पदच्छेदं यदि पश्यामः तर्हि प्रकृते रुदोः इति षष्ठ्यन्तं पदं भवति। ऋत् च उ च ऋदु पदच्छेदविषये व्याख्याता कथयन् अस्ति। ऋत् उ अनयोः समाहारे सौत्रं पुंस्त्वं नाम ऋत् च उ च अनयोः द्वन्द्वः वर्तते, परन्तु द्वन्द्वोऽपि कीदृशः इति चेत् समाहारद्वन्द्वः अनयोः वर्तते इति भावः। तत्र आम् अन्यथा ऋत्वोः इति वक्तव्यं भवति स्म, परन्तु ऋद्वोः इति वक्तव्यं भवति स्म। ऋद्वोरप् इति, परन्तु ऋदोरप् इत्युक्तं तर्हि समाहारेपि पुंस्त्वं यत् प्रयुज्यमानं वर्तते तत् सौत्रं भवति। एषा अपि व्यवस्था अस्माकं कृते नूतना नास्ति, यतः वयं जानीमः तत्र ह्रस्वदीर्घप्लुतः ऊकारोच्छ्रस्वदीर्घप्लुतः इत्यादिषु एषा व्यवस्था अस्माभिः तत्रैव न अन्यत्रापि स्थलेषु असकृत एषा व्यवस्था अस्माभिः दृष्टा वर्तते। नाम वेदे एतादृशी व्यवस्था भवति, छन्दोवत् सूत्राणि इति कृत्वा अत्रापि ऋषिणा अथवा तत्र सूत्रप्रणयने ऋषिभिः एवं रीत्या व्यवस्था आचर्यते। भवतु। प्रकृते अकर्तरिचकारके संज्ञायाम् इत्यतः अकर्तरिचकारके भावे इति च अनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। तत्र सूत्रार्थः मूले अपि प्रदत्तः वर्तते। ऋवर्णान्तात् उवर्णान्तात् अप्स्यात् तदन्तविधिना अयं सूत्रार्थः लभ्यते। व्याख्याता कथयति ऋदन्तात् उवर्णान्तात् च अप्स्यात् भावे अकर्तरिचकारके इत्यर्थः। घञपवादः घञः प्राप्तः भवति, तस्यायम् अपवादः, अस्यापि अपवादः अस्माभिः पूर्वं मध्ये बहवः पठितः। सम्यक् उदाह्रियते। करः इति प्रथमम् उदाहरणम् अस्ति। उदाहरणेषु तथा विशेषः नास्ति रूपसिद्धौ इति कृत्वा ग्रन्थकारेण नाम व्याख्यात्र तान्यमानि उदाहरणानि न व्याख्यायमानानि सन्ति। कृविक्षेपे इति धातोः अप् भवति, यतः ऋदन्तः सः धातुः दीर्घऋकारान्तः एव च अपेक्षितः। यदा ऋत् इति तपरकरणम् अपि तत्र वर्तते, दीर्घस्य च ऋवर्णस्य ग्रहणं कृतं वर्तते। एवं खलु। अतः तत्र कृधातोः अप् धातोः गुणः सार्वधातुकार्धधातुकयोः कर अकरः नाम विक्षेपणं विकीर्णनं तदा गृनिगरणे इत्यस्मात् गरः निगलनं, श्रु हिंसायाम् इत्यस्मात् अग्रे शरः इति दृश्यते। तथा पवः इत्यस्ति, पवनं पवः, पूयपवन इत्यस्मात् पवः ऊकारान्तस्य इदम् उदाहरणं नैव, ततः पूर्वं यवः इति अस्ति खलु। तर्हि युमिश्रणामिश्रणयोः धातोः गुणः अवादेशः यवः, लूयछेदने धातोः गुणः अवादेशः लवः,
ष्टुञ् तस्य स्तु इति अवशिष्यते। उकारान्तात् धातोः अपि गुणः अवादेशः। स्तवः पवः इत्यत्र पू इत्यस्मात् तदेव अप्रत्ययः धातोः गुणः अवादेशः पवः इति च सिद्ध्यति। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामः। षत्वसम्बद्धं सूत्रं भवति। तत्र व्याख्याता किमपि न कथयन्नस्ति, वयं पठामः। वृक्षासनयोर्विष्टरः इत्यस्ति। तत्र वृक्षासनयोः सप्तमी विभक्तेः द्विवचनान्तं भवति। विष्टरः इति प्रथमान्तं भवति। वृक्षश्च आसनञ्च वृक्षासने तयोः एवं विग्रहः द्रष्टव्यः। विष्टरः इति प्रथमान्तमिति उक्तमेव। मूले कथयति अनयोर्विपूर्वस्य स्त्रः षत्वं निपात्यते इति। स्त्रुधातुः स्त्रुञ आच्छादने तर्हि अनयो नाम वृक्षार्थे गम्यमाने आसनार्थे वा गम्यमाने विपूर्वकात् स्त्रुधातोः अच् प्रत्ययः विधीयते केन रुदोरप् नाम अपासम्बन्धः अस्ति। अतः तेन अपासम्बन्धः वर्तते यस्य षत्वविधेः सः षत्वविधिः अत्र समुचितम् अवसरं दृष्ट्वा ग्रन्थकारेण प्रस्तूयमानः वर्तते खलु। तर्हि विष्टरः आसनं वृक्षः आसनं तर्हि वि स्तृ अच् वि स्तर् अच् वि स्तरत् एतेन निपात्यते षत्वं। विष्टरः तर्हि वृक्षः इत्यपि भवति, आसनम् इत्यपि भवति इति। सम्यक् कथयति वृक्ष इति किं वाक्यस्य विस्तरः। तत्र वृक्षार्थः आसनार्थो वा यदि नास्ति तर्हि तु षत्वं न भवति इति भावः। समीचीनम् इति विशेषः अयम्। तदनन्तरम् अग्रे सूत्रं भवति ग्रहवृद्रुनिश्चिगमश्च इति। तत्र ग्रहवृद्रुनिश्चिगमः इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। च इति अव्ययपदं भवति। तत्र ग्रह वृ दृ निपूर्वकात् चि निस्पूर्वकात् चि निश्चि गम् येषां समाहारद्वन्द्वः अत्र भवति। अकर्तरिचकारके भावे रुदोरपित्यतः अप् धातोः प्रत्ययः परश्च एते अत्र अनुवर्तन्ते। सम्यक्। ततः सूत्रार्थः द्रष्टव्यः वर्तते। मूले तु शेषपूरणेन सूत्रार्थः उक्तः अप् स्यात् तावदेव। व्याख्यात्रा कथयति ग्रह वृ दृ निश्चि गम् येषां द्वन्द्वः अप् स्यादिति शेषः। घञचोरपवादः कथयति निष्पूर्वात् चिञः अजपवादः केन एरचित्तेन प्राप्यते। इतरेभ्यस्तु घञपवादः भावे अकर्तृकारकसंज्ञायाम् इत्यनेन प्राप्तः यः घञ् सः अनेन बाध्यते। अतः उक्तवान् मूले घञचोरपवादः। तर्हि ग्रहधातोः उपादाने ग्रह उपादाने इत्येतस्मात् ग्रहः इति सिद्ध्यति। ग्रहणम् इत्यर्थः। वरः वृधातोः वरः वर्णम् इत्यर्थः। दृधातोः दरः एवं खलु हिंसा इत्यर्थः। निश्चि धातोः निश्चयः तद् गुणः भवति, अयादेशश्च भवति। गमनम् इत्यर्थे गमधातोः गमः इति भवति। रुदोरपित्यनेन न प्राप्यते इति कृत्वा एतत् सूत्रारम्भः। यतः अस्मिन् सूत्रे दीर्घऋकारान्ताः धातवः न सन्ति, न च उकारान्ताः धातवः
वर्तन्ते इति भावः। सम्यक्। अत्र वार्तिकं पठ्यते। व्याख्याता इङ्गितं करोति वशिरण्योरिति मूले पश्यामश्चेत् वशिरण्योरुपसङ्ख्यानम् इति भवति। तत्र वशिरण्योः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। उपसङ्ख्यानम् इति प्रथमान्तं भवति। नाम वश अपि च रण अनयोः द्वयोरपि धात्वोः उपसङ्ख्यानं सूत्रे कर्तव्यम् इति भावः। सम्यक्। तर्हि वशः वशधातोः अपि वशः रणधातोः अपि रणः तदेव भावार्थः अथवा कर्तृजकारकसंज्ञानमिति कर्तृभिन्नार्थोऽपि गृहीतुं शक्यः। व्याख्याता कथयति वार्तिकं खञपवादः अप वश इति वशकान्तौ भावे अप इच्छेत्यर्थः। यद्यपि वशधातुः छान्दसः तथापि वष्टिभागुरित्यादिप्रयोगात् लोके प्रयुज्यते इति भावः। एवमेवं यतः स्वयमपि मङ्गलाचरणे नाम बालमनोरमा ग्रन्थस्य मङ्गलाचरणे वासुदेवस्तु वष्टिबालमनोरमाम् इति कथयति खलु। अतः तत्र तत्र अस्य धातोः लोकप्रयोगसमर्थनं न विस्मरति ग्रन्थकारः यत्र यत्र ग्रन्थकारः नाम व्याख्याग्रन्थकारः यत्र यत्र वशधातोः प्रसङ्गः उपस्थितः भवति इति भावः। अस्तु। ततः रणः इति व्याख्याता कथयति रणन्ति शब्दायन्ते अस्मिन् इति रणः सङ्ग्रामः अधिकरणे अत्र अप् दृश्यते नाम एतादृशव्युत्पत्त्या ज्ञायते। अस्तु। अत्र पुनः वार्तिकम्। तत्र घञ्यर्थे कविधानम् इत्यस्ति। घञः अर्थः घञर्थः तस्मिन् घञर्थे सप्तम्यन्तं भवति। कविधानं कस्य विधानं कविधानं प्रथमान्तं भवति। व्याख्याता कथयति वार्तिकमिदं कथयति स्थास्नापाव्यधिहनि युद्ध्यर्थमिति वार्तिकशेषयोः भाष्ये पठितम् इति वक्तव्यं। किम् इदं वार्तिकम् इति एवं खलु इति अहं चिन्तयामि। अस्तु। ततः उदाह्रियते प्रस्थः विघ्नः इति उदाहरणद्वयं। व्याख्याता कथयति प्रतिष्ठन्ते अस्मिन् धान्यानि प्रस्थः नाम तदेव परिमापकविशेषः। तर्हि प्रस्था ककारस्य इतसंज्ञा लोपः आतो लोपेटि च इति आलोपः प्रस्थ प्रस्थविभक्तिकार्ये कृते प्रस्थः एवं खलु। ततः मूले विघ्नः इति उदाहरणं प्रदत्तं वर्तते। अस्तु। तद् अग्रे वक्ष्यते। व्याख्याता कानिचन उदाहरणानि इतोपि कथयन्नस्ति। प्रश्नान्ति अस्मिन् इति प्रश्नः यत्र प्रस्नानं कुर्वन्ति तादृशस्थानविशेषः प्रश्नः। प्रपिबन्ति अस्यामिति पात्रविशेषः। आविध्यन्ति अस्मिन्निति आविधम् आविध्यन्ति अत्र वेधनं भवति तादृशस्थानं। कथयति ग्रहिज्या वै व्यधि इति सम्प्रसारणम् इति सिद्धवत्कृत्याः विघ्न इति विहन्ति अस्मिन् मनांसि इति विघ्नः। तर्हि ग्रहिज्या वै व्यधिवष्टि इति सम्प्रसारणविषयः क्व उच्यमानः वर्तते। विघ्न इत्यत्र तु हनधातुः वर्तते।
तत्र तु ग्रहीज्या वै व्यधिवष्टि नाम सम्प्रसारणप्रसङ्गः यः कोऽपि नास्ति मानव। अतः प्रकृते सम्प्रसारणविषयः यः व्याख्यात्रा उच्यमानः वर्तते सः पूर्वं यान् प्रयोगान् सः उक्तवान् वर्तते तत्र क्वचित् सम्बन्धः द्रष्टव्यः मानव। पूर्वं सः किम् प्रश्नः इति उक्तवान्, स्ना इति अस्ति चेत् सम्प्रसारणप्रसङ्गः नास्ति, प्रपिबन्ति इत्युक्तवान्, पिबधातोः स्थाने न पा इत्येव अस्ति तत्र मूलतः, प्रपा इति भवति, तत्रापि सम्प्रसारणप्रसङ्गः नास्ति। अविध्यन्ति अस्मिन् इति आविधं, तर्हि विधधातुः अपि अत्र स्वीकृतश्चेत् आविधम् इति रूपं यत् साध्यते तत्रापि सम्प्रसारणप्रसङ्गः नास्ति। नैव अस्ति व्यधधातुः, विध इति नास्ति, सम्यक् उक्तवान्। अविध्यन्ति अस्मिन् तर्हि व्यधधातुः भवति, तस्य सम्प्रसारणं यदा क्रियते तदा तत्र व्यध एवं खलु यकारस्य सम्प्रसारणं भवति आदौ, ततः न सम्प्रसारणमिति वकारस्य सम्प्रसारणं न भवति, तद् अस्माभिः सर्वं पूर्वं पठितं वर्तते। अतः विध आङ्गुपसर्गः आविध इति तत्र ग्रहिजा व्यधिवष्टि इत्यनेन सम्प्रसारणं भवति इति सिद्धवत् कृत्य किमपि नास्ति। मूले इमानि उदाहरणानि न दृश्यन्ते कदाचित्, व्याख्यातुः पुरतः मूले इमानि उदाहरणानि अपि स्युः। कानि? प्रश्नः, प्रपा, आविध्यम्, आविधम् इत्यादीनि। अस्तु, इति सिद्धवत् कृत्याः विघ्न इति मूले प्रस्थः एतदनन्तरं विघ्नः इति उदाहरणं दृश्यते। विघ्न इति कथयति अग्रे, विहन्ति अस्मिन् मनांसि, विहन्ति अस्मिन् मनांसि इति विघ्नः। वस्तुतः विहन्यन्ते अस्मिन् मनांसि इति वा वक्तव्यं। विहन्ति अर्थात् तत्र विहन्ति इति प्रथमपुरुषस्य एकवचनम् अस्ति खलु, तर्हि कर्ता कश्चन अध्याहार्यः भवेत्, नाम कश्चन यस्मिन् मनांसि विहन्ति नाशयति सः विघ्नः भवति। अधिकरणे अत्र प्रत्ययः तर्हि अप् ज्ञेयः। अस्तु, तर्हि पूर्वकात् हनधातोः अप् नैव घञर्थे कविधानम् इत्यनेन सर्वत्र क प्रत्ययः। पूर्वं मया क्वचित् आविधम् इत्यत्र क प्रत्ययः उक्तश्चेत् अप्रत्ययः उक्तश्चेत् परिष्करणीयम्। अस्तु, तर्हि क इत्येतस्य अ अवशिष्यते। विहन् अग्रे प्रक्रियां कथयति व्याख्याता। गमहन इति उपधः लोपः, विह्न होहन्ते नुण्णेषु इति कुत्वं विघ्न अविघ्न इति सिद्ध्यति। अग्रे कथयति आयुध्यते अनेन इति आयुधम् इत्यप्युदाहार्यम् इत्यस्ति। घञर्थे कविधानम् इत्यनेन आयुधशब्दोऽपि सिद्ध्यति इति विशेषः। सम्यक्। अग्रे इदानीम् अग्रिमं वार्तिकम् अत्र पश्यामः। द्वित्वप्रकरणसम्बद्धं वार्तिकम् अग्रिमं भवति। व्याख्याता इङ्गितं करोति द्वित्वप्रकरणे इति। मूलं पश्यामश्चेत् तत्र वार्तिकम् एवं भवति। द्वित्वप्रकरणे के क्रियादीनामिति वक्तव्यं। पुनः पठामि, क्षन्तव्यः। द्वित्वप्रकरणे के क्रियादीनामिति वक्तव्यम् इति तत्र वार्तिकं वर्तते। तत्र द्वित्वप्रकरणे इति सप्तम्यन्तं भवति। तत्र
के इत्यपि सप्तम्यन्तं भवति। ततश्च कृञादीनाम् इत्यपि इति षष्ठ्यन्तं भवति। उपसङ्ख्यानम् इति च तत्र प्रथमान्तं भवति। कृञ आदिः येषां ते कृञादयः इति तत्र विग्रहः ज्ञातव्यः। सम्यक्। ततः परम् अग्रे द्रष्टव्यम्। वार्तिकस्य अर्थः अस्माभिः द्रष्टव्यः। व्याख्याता कथयति एकाचो द्वे प्रथमस्य इति द्वित्वप्रकरणे इत्यर्थः। षाष्ठं यद्द्वित्वं वर्तते। के क्रियादीनामिति कप्रत्यये परे क्रियादीनाम् एकाचः प्रथमस्य द्वे स्थित्यर्थः। सम्यक्। कप्रत्ययेन नाम घञर्थे कविधानमिति यदुक्तं घञर्थः च तत्र कः इत्यपि वयं जानीमः। किं भावे अपि च अकर्तरिचकारके संज्ञायाम् अकर्तरिकारके तत्र विशिष्टा एषा व्यवस्था उच्यमाना वर्तते। तर्हि चक्रम् इति साध्यते। तर्हि तत्र कृ धातोः क प्रत्ययः प्रकृतवार्तिकेन द्वित्वं। तत्र कृ कृ आ हलादिशेषः नैव उरुदत्वं कर्कृ अ ककृ अ हलादिशेषः कुहोश्चुः च कृ अ यण् चक्र एवं खलु विभक्तिकार्ये कृते चक्रम् इति सिद्ध्यति। व्याख्याता कथयति स्थास्ना इत्यस्य उपलक्षणत्वात् क्रियः कः एवं खलु। तत्र पूर्वं घञर्थे कविधानं तत्र उक्तं खलु स्थास्नापा व्यधिहने युध्यर्थम् इति वार्तिकशेषः भाष्ये पठितः। तर्हि घञर्थे कविधानं घञर्थे कविधानं कर्तव्यं धातोः तत्र धातवः न निर्दिष्टाः एवं खलु। अपि च नैव तत्र इति वार्तिकशेषः भाष्ये पठितः। वस्तुतः अधुना मम किञ्चित् तत्र स्पष्टता अभूत्। पूर्वं मया उक्तं खलु मूले नोक्तम् अस्ति इति। व्याख्यातुः पूर्वं किञ्चित् वचनं पश्यन्तु। तत्र किञ्चित् परिष्कर्तुम् इच्छामि आत्मानं कृपया। तत्र इति सिद्धवत् कृत्याः सम्यक् लिखितवान् सः। मम एव अज्ञानं। भाष्ये यद् वार्तिकमस्ति खलु स्थास्नापाव्यधिहनि युध्यर्थम् इति खलु ततः उदाहरणद्वयमेव मूले उक्तमस्ति। प्रस्थः विघ्नः कौमुद्याः मूले। अन्यानि उदाहरणानि व्याख्यात्रा उदाहृतानि। स्था प्रश्नः पा प्रपा व्यधि आविधम् इति भाष्यस्थानीयमानि उदाहरणानि भवन्ति। तत्र वार्तिकशेषः भाष्ये पठितः वर्तते। एषः किं घञर्थे कविधानम् एवं खलु। तेन वार्तिकेन कदाचित् प्रत्ययभेदः अस्ति स्थासा इत्यनेन, परन्तु कविधानम् अपि तत्र क्रियते इति भावः। सम्यक्। अधुना अत्र आगच्छतु किं कथयति स्थास्ना इत्यस्य उपलक्षणत्वात् क्रियः कः नाम क्रियोऽपि कः भवति। यथा घञर्थकविधानम् इत्यनेन कविधानं यदि वक्तव्यं तर्हि स्थास्ना इत्यत्र पठिताः ये धातवः तेभ्यः एव खलु वक्तव्यं। यथा तेन वार्तिकेन सम्बन्धः घञर्थकविधानम् इत्यनेन वर्तते। तर्हि कृधातुस्तु तत्र नास्ति खलु। नास्ति इति कृत्वा एव तत्र उपलक्षणत्वात् नाम उपलक्षणभूतः सः वर्तते। तेन गृधातोः अपि तत्र ग्रहणं भवति इति उच्यते। एवम् उपलक्षणबलेन बहुत्र बहुविधानि कार्याणि अस्माभिः साध्यन्ते साधितानि च वर्तन्ते। नायम् अपि विषयः अस्माकं कृते विनूतनः।
अतः चक्रम् इत्यत्र अयं विचारः प्रवृत्तः। ततः क्रियते शत्रुवधः अनेन इति विग्रहः। क्व चक्रम् इत्यत्र चक्रमुत्थाप्य यथा सुदर्शनचक्रम् इति वर्तते खलु इति तत्र विग्रहः वर्तते। कित्वान्न गुणः द्वित्वम् अभ्यासकार्यं तत्सर्वं चक्र इति इत्येतस्य रूपसिद्धिकथनवेलायां मया उक्तमेव। एवं ततः चिक्लिदम् इति उच्यते। अत्रापि तथैव नाम उपलक्षणत्वात् नाम स्थासना इति उपलक्षणत्वात् क्लिद् धातोरपि ग्रहणं कर्तव्यं भवेत्। तर्हि क्लिद् तत्र कित्वात् लघुपदगुणः न भवति। क्लिद् कीक्लिद् चिक्लिद् चिक्लिद सु अं विभक्तिकार्यं सर्वं कृत्वा चिक्लिदम् इति भवति। क्लिदु आर्द्रीभावे इति भवति खलु। ततः चङ्क्रमः एवं खलु। तत्र क्रमधातुः वर्तते न वा? क्रमधातोः कप्रत्ययः क्रमपादविक्षेपे एवं खलु। ततः द्वित्वप्रकरणे क्रियादिनाम् इति वक्तुमिति धातोः द्वित्वप्रकरणे इत्यादिनां वार्तिकेन द्वित्वं भवति। क्रम तर्हि कक्रम चक्रम नुगतोऽनुनासिकान्तस्य इति सूत्रं पूर्वं पठितं खलु। तेन नुगागमः भवति। परसवर्णत्वादिकं सर्वं कृत्वा चङ्क्रम इति सिद्ध्यति। क्रमपादविक्षेपे इत्येतस्य खलु अयं धातुः इति धातोः किल इदं रूपम् अस्माभिः साधितम्। अतः तदर्थं गृहीत्वा भावे अकर्तृचकारके वा घञ्यर्थे कविधानम् इत्युच्यमानमस्ति खलु। अतः भावे अकर्तृचकारके वा कश्चन अर्थः अत्र गृहीतुं शक्यः। चक्नसः इत्यपि पाठः दृश्यमानः अस्ति प्रकोष्ठे। क्नसु वर्णदीप्त्योः इति धातोः क्नस् क क्नस् अ क्नस् क्नस् अ क क्नस् अ च क्नस् अ चक्नस विभक्तिकार्ये कृते चक्नसः इति अपि प्रयोगः दृश्यते, साधयितुं शक्यते इति एतावान् विशेषः अस्मिन् वार्तिके भवति। सम्यक्। ततः अग्रिमं सूत्रम् अधुना पठामः। तत्र सूत्रं भवति उपसर्गेदः इति। उपसर्गे इति सप्तम्यन्तं भवति, अधः इति पञ्चम्यन्तं भवति। तत्र भावे अकर्तरिचकारके रुदोरपित्यतः अप् धातोः प्रत्ययः परश्च एते च अनुवृत्तयः इमाः अनुवृत्तयः अत्र लभ्यन्ते। व्याख्याता वदति अद इति छेदः अप्स्यादिति शेषः। मूले उक्तं खलु अप्स्यात्। व्याख्याता वदति अदो नैव उपसर्गे उपपदे अदधातोः अप्स्यादित्यर्थः। घञोपवादः, घञः अयमपवादः। सम्यक्। इदानीं घञ् अपि च परतः घस्लादेशविधायकं सूत्रं द्वैतीयिकं पठ्यमानं वर्तते। मूले व्याख्यायां च दृश्यते घञपोश्च इत्यस्ति। तत्र घञ्च अप् च घञपौ तयोः घञपोः सप्तमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। व्याख्याता कथयति अदो जग्धिः
सूत्रं कथमस्ति? अदो जग्धिर्ल्यप्तिकिति इत्यतः अधः इति लुङ्सनोर्घस्लु इत्यतः घस्लु लुङ्सनोर्घस्लु इत्यतः घस्लु इति चानु वर्तते। तदा अदेरिति मूले सूत्रार्थः द्रष्टव्यः। अदेर्घस्लु स्यात् घञ्यपि च घञ् परतः अपि च परतः इति भावः। व्याख्यातः अपि चेति। अस्तु, उदाह्रियते विघसः। तर्हि प्रथमम् उदाहरणमस्ति प्राघसः। प्र इति उपपदात् अधभक्षणे इति धातोः उपसर्गे दः इत्यनेन अप्, तस्मिन् अपि परतः घञ्ञपोश्च इत्यनेन घस्, घस्लादेशः, तस्य घस् इति अवशिष्यते। प्रघस प्रघस इति सिद्ध्यति। तत्र प्रघस इत्येतस्य अर्थचर्चा न च मूले वर्तते न च व्याख्यात्र कृता वर्तते। अतः वयमेव एकवारं कोशं पश्यामः। यद्यपि धातोः अर्थमादाय अपि तत्र अर्थनिर्णयः कर्तुं शक्यते। दैत्यः, असुरः। अस्तु, ततः विघसः, विपूर्वकात् अदधातोः अप् अदधातोः घस्लादेशः विघसः इति सिद्ध्यति। अस्यापि प्रायः तादृशः एव अर्थः वर्तते। भोजनविशेषः, भोजनशेषः इत्यपि उच्यते। आहारः इत्यपि अस्ति। अस्तु, ततः उपसर्गे किं घासः, उपसर्गे अधः इत्युक्तं खलु। उपसर्गः अपेक्षित एव। यदि सः नास्ति तदा तु तत्र अदधातोः घञ् परतः न अदधातोः घञ् एव भवति, अप् न भवति। घस्लादेशस्तु भवति, यतः घञ्पोश्च इति उच्यमानमस्ति। अतः घासः इति सिद्ध्यति। व्याख्यातः कथयति अपि चेति। अपि चेदिति क्व आयातं मूले? अपि तद् सूत्रे एव घञ् अपि चेति। अस्तु, अग्रे कथयति षष्पं बालतृणं घासः इत्यमरः। नाम प्रत्युदाहरणतया घासः इति यदुदाहृतं तत्र कोशं कथयन्नस्ति ग्रन्थकारः। तावदेव व्याख्याता ग्रन्थकारः। समीचीनम्। इति अयं कश्चन विशेषः भवत्यत्र सूत्रे। इदानीं पुनः तत्रैव, नाम मुख्याधारा या वर्तते का, उत्तरकृदन्तप्रकरणस्थः। नाम मध्ये अयं घस्लादेशः उक्तः सम्बन्धकारणात्, सूत्रसम्बन्धकारणात्। सूत्रं वर्तते नौ न च इत्यस्ति। नौ इति सप्तम्यन्तं भवति, णः इति लुप्तप्रथमान्तं भवति। कथयति तदपि व्याख्यातः णेति लुप्तप्रथमाकं च इति अव्ययपदं भवति। सम्यक्। उपसर्गे अधः इत्यतः अधः इत्यनुवर्तते। भावे अकर्तृचकारके रुदोरपु इत्यतः अपु धातोः प्रत्ययः परश्च एते च अनुवर्तन्ते। सम्यक्। तत्र सूत्रार्थः उच्यते नौ उपपदे अदेः णः स्यादप् च। एवं खलु। तर्हि प्रकृते उदाहरणमस्ति न्यादः निघसः इति।
णप्रत्यये परतः तु घस्लादेशः न भविष्यति, अप्रत्यये परतः घस्लादेशः भविष्यति। तदेव व्याख्याता कथयति निघसिति घञपोषिति घस्ल भावः वा न वा। तर्हि न्यादः निघसः अर्थः कः? यद्यपि धातोः अर्थः तु अस्ति एव, परन्तु उपसर्गवशात् कदाचित् अर्थभेदः अपि स्यात्। न्यादः इति आहारः इत्येव अर्थः दृश्यते कोशे, अमरे चापि। अपि च निघसः अस्यापि आहारे एव अर्थः दृश्यते कोशे। अस्तु, ततः अग्रिमं सूत्रमधुना पठामः। सूत्रं दृश्यते अग्रे। व्यधजपो व्याख्याता इङ्गितं करोति। व्यधजपोः मूले पश्यामश्चेत् व्यधजपोरनुपसर्गे इति। तत्र व्यधजपोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति, अनुपसर्गे इति सप्तम्यन्तं भवति। व्यधज जप च व्यधजपौ तयोः व्यधजपोः। व्याख्याता कथयति पञ्चम्यर्थे षष्ठी। सम्यक्। न उपसर्गः अनुपसर्गः तस्मिन् अनुपसर्गे इति इदं सप्तम्यन्तं भवति। सम्यक्। ततः अग्रे उच्यते अप्स्यादिति शेषः। मूले अप्स्यात् नाम शेषपूर्णेन सूत्रार्थः उक्तः वर्तते इति भावः। विस्तरेण व्याख्याता कथयन् अस्ति व्यध जप आभ्याम् अप्स्यात् न तु उपसर्गे इत्यर्थः। उपसर्गः नापेक्षितः। व्यधः जपः। सम्यक्। तर्हि व्यधः इत्येव धातुः प्रसिद्धः वर्तते, ताडनार्थकः इत्यस्ति। अपि च जपः जप व्यक्तायां वाचि मानसे च इति भवति खलु, सोऽपि धातुः प्रसिद्धः वर्तते। व्याधः इत्येतस्य ताडनम् इत्यपि अर्थः भवितुम् अर्हति। वेधः इति अर्थः वर्तते, नाम आखेटक्रियाविशेषः। सम्यक्। जपः तु प्रसिद्धः अस्ति एव। आम्, व्याख्याता कथयति उपसर्गे तु आव्याधः, तत्र तु घञ् एव, अत उपधायाः इत्यनेन वृद्धिः च भवति। उपजापः मन्त्रभेदः इति च उच्यमानं वर्तते। अतः अत्र उपसर्गः अस्ति इति कृत्वा अप् न भवति, घञ् एव भवति इति भावः। कथयति उपजापः मन्त्रभेदः इति पैशून्यम् इत्यर्थः। ओहो, तर्हि एतादृशः नाम मत्रिगुप्तभाषणे, गुप्तभाषणं मन्त्रः इत्यपि अर्थः भवति खलु। पैशून्ये अपि तादृशं गुप्तभाषणं भवति खलु, कोऽपि अन्यः न शृणुयात् कस्यचित् रहस्यम् अन्यत्र गत्वा उच्यते, तदर्थे अपि इदं प्रयुज्यते शब्दः। सम्यक्, समीचीनम्। अग्रिमं सूत्रं दृश्यते मूले व्याख्यायाञ्च स्वनहसोर्वा इति। तत्र स्वनहसोः इति तत्र षष्ठीविभक्तेः द्विवचनान्तं भवति, वा इति प्रथमान्तं भवति। स्वञ्च हश्च स्वनहसौ, स्वनश्च हश्च स्वनहसौ, तयोः स्वनहसोः इति। तत्र पञ्चम्यर्थे षष्ठी दृश्यते अस्ति इति व्याख्याता कथयति। प्रकृते तदेव भावे अकर्तृचकारके रुदोरपित्यतः अपु धातोः प्रत्ययः परश्चयति च अनुवर्तन्ते। व्याख्याता कथयति अविधिशेषः। मूले उक्तं खलु अप्। सूत्रार्थं च विस्तरेण कथयन् अस्ति स्वन हस आभ्याम् अब्वा इत्यर्थः। विकल्पेन भवति, नाम पक्षे घञ् अपि भवति, मूले उक्तमेव खलु पक्षे घञ्। तर्हि स्वनः स्वानः, हसः हासः। स्वनः नाम शब्दः, स्वानः अपि शब्दः, स्वनशब्दे इत्यर्थः वर्तते। हसः हासः, हसे हसने इति धातुः वर्तते। अतः हसः हासः इति उभयथा अपि प्रयोक्तुं शक्यते।
अतः कुतः हासः इत्यपि प्रयोक्तुं शक्यते, कुतः हसः इत्यपि प्रयोक्तुं शक्यते। एवं खलु। अग्रे अनुपसर्ग इत्येव नाम गतसूत्रात् तत्र व्यधजपोरनुपसर्ग इत्यतः अनुपसर्गे इति अनुवर्तते एव इति भावः। अतः प्र उपसर्गः यदि पूर्वं तदा तु घञेव प्रस्वानः प्रहासः इति तावदेव। प्रस्वनः प्रहसः इति तु न भवति। सम्यक्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति यमः समुप। तत्र मूले पश्यामश्चेत् सूत्रं दृश्यते यमः समुपनिविषु च, यमः समुपनिविषु च। तत्र यमः इति भवति पञ्चम्यन्तं, समुपनिविषु इति भवति सप्तम्यन्तं, सप्तमीविभक्तेः बहुवचनान्तं। सम्यक्। तत्र समुपनिविषु अत्र सम् उपनि वि येषां द्वन्द्वः इति कथयति व्याख्याता, नाम इतरेतरयोगद्वन्द्वः इति भावः। चकारात् अनुपसर्गे इति समुच्चीयते, नाम व्यधजपौरनुपसर्गे इत्यतः अनुपसर्गे इति लभ्यते इति भावः। अपि च भावे अकर्तृचकारके संज्ञायाम् इत्यतः अकर्तृचकारके इति व्यधजपौरनुपसर्गे इत्यतः अनुपसर्गे इति उक्तमेव स्वनः सोर्वा इत्यतः वा रुदोरप् इत्यतः अप् धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। अग्रे कथयति एष्वनुपसर्गे चेति, मूले पश्यन्तु एष्वनुपसर्गे च यमेरब्वा इति उच्यमानम् अस्ति। तर्हि सम उपसर्गपूर्वकत्वात् उदाह्रियते संयमः, संयामः। संयमशब्दस्य अर्थः इन्द्रियनिग्रहार्थे प्रसिद्धः खलु, संयामः इत्यपि प्रयोक्तुं शक्यते। एवं खलु। ततश्च उपयमः, उपयम इति अर्थः क्वचित् पूर्वं पठितः इति स्मरामि। तत्र विवाहः इति अर्थः भवति। आत्मनेपदप्रकरणे क्वचित् सूत्रे अयं शब्दः आगतः इति स्मरन्नस्मि। अस्तु, उपयामः इत्यपि वक्तुं शक्यते। नियमस्तु प्रसिद्धः निपूर्वकात्, उपपूर्वकात् उपयमः उपयामः, निपूर्वकात् नियमः नियामः। ततः विपूर्वकात् वियमः वियामः। अस्य कः अर्थः स्यात्, नाम नियम इत्यस्य वैपरीत्यं स्यात् वा नैव, संयमः अथवा दुःखम् इत्यपि दृश्यते कोशेषु अर्थः। विपूर्वकात् वियमः। अस्तु, ततः यमः समुपनिविषु अपि च विकल्पेन इदमुच्यते खलु। एषु उपसर्गेषु सत्सु यमः विकल्पेन अप् भवति, पक्षे घञ् अपि दृष्टः। तर्हि यमः यामः इति कुतः उच्यमानं वर्तते? तत्र च ग्रहणेन चकारात् अनुपसर्गे, ओहो तथा, सम्यक् सम्यक्, अनुपसर्गे यद् स्वीक्रियते खलु तस्य इदं फलम्। उपसर्गः नास्ति चेदपि यमः यामः इति विकल्पेन अप् भवति। एकस्मिन् पक्षे अप्, अपरस्मिन् पक्षे च घञ्, यमः यामः इति सिद्ध्यति इत्यर्थः। सम्यक्। इमानि अत्र उदाहरणानि भवन्ति। अग्रे अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति नौ गादनद, मूले सूत्रं पश्यामश्चेत् नौ गादनदपठस्वनः इति वर्तते। तत्र नौ इति सप्तम्यन्तं भवति, गादनदपठस्वनः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति गादनदपठस्वन येषां द्वन्द्वः। प्रकृते भावे अकर्तरि च कारके इत्यतः कर्तरि कारके, स्वनः सौर्वा इत्यतः वा रुदौरप् इत्यतः अपु
धातोः प्रत्ययः परश्चैते च विकाराः लभ्यन्ते। सम्यक्। व्याख्याता कथयति अव्वेति शेषपूर्णमिदं मूले उक्तं खलु अव्वा स्यात् इति। तर्हि नि उपसर्गः तु सर्वत्र भविष्यति। धातवः गद नद पठ स्वन क्रमशः एते गदव्यक्तायां वाचि टुनदि समृद्धौ पठव्यक्तायां वाचि स्वनशब्दे एते धातवः अत्र भवन्ति। क्रमशः उदाहरणानि निगदः निगादः शब्द एव प्रायः यद् निगद्यते मुखात् स एव अर्थः अत्र स्यात्। विशिष्टः अर्थः तु द्रष्टव्यः। भाषणम् इति कथयति समानः एव अर्थः। अग्रे निनदः निनादः प्रसिद्धः विषयः अस्ति। निपठ प्रसिद्धः शब्दः अस्ति इति भावः। निपठः निपाठः निपठ इति विशेषः अर्थः कश्चन विवक्ष्यते वा नैव पाठः इत्यमरः इति कथयति। निस्वनः निस्वानः एवं खलु निस्वन शब्दः इत्येव तस्यापि अर्थः दृश्यते कोशेषु। अस्तु अग्रे सूत्रं भवति क्वणो वीणायां च इति। क्वणः पञ्चम्यन्तं भवति वीणायाम् इति सप्तम्यन्तं भवति च इति अव्ययपदं भवति। तत्र भावे अकर्तरि चकारके स्वनः सोर्वा इत्यतः वा व्यधजपौरनुपसर्गे इत्यतः अनुपसर्गे ऋदौरपि इत्यतः अपु नौगदनदपठस्वनः इत्यतः नौ इति चानुवर्तते। धातोः प्रत्ययः परश्च इति चापि। मूलेपि सूत्रार्थः अस्ति। व्याख्यात्रापि सूत्रार्थः उक्तः वर्तते। व्याख्यातारम् आदौ पश्यामः। नौ उपपदे च तत् इतरस्मिन् उपसर्गे असति च अन्यः उपसर्गः नापेक्षितः नि इत्येव अपेक्षितः उपपदभूतः। वीणाविषयाच्च इत्यर्थः। वीणाविषयात् वीणाविषये गम्यमाने तत्र क्वणधातोः अप्रत्ययः भवति इति भावः। विकल्पेन भवति इति भावः। अधुना मूले पश्यामः। नावुपसर्गे च वीणाविषयाच्च क्वणतेः अब्वा स्यात् इति अग्रे उच्यते। ननु व्याख्यात्र कश्चन विचारः उच्यमानः वर्तते न। मूलस्य पङ्क्त्यर्थं कश्चन पूर्वपक्षः नाम अवतरणिकारूपेण वचनम् उच्यमानमस्ति। कथयति ननु क्वणश्च इत्येतावता नौ उपसर्गे च क्वणः अव्वा इति अर्थलाभात् वीणाविषयादपि क्वणः सिद्धेः वीणायामिति व्यर्थमित्यतः वीणाग्रहणं प्राद्यर्थमिति। नाम सोपसर्गार्थम् इत्यर्थः। एवं खलु। अत्र विशेषः जागरूकतया अवगन्तव्यः। वीणाग्रहणं प्राद्यर्थं प्रादिषु उपपदेषु सत्सु एव वीणार्थः गम्यते। नि इति उपसर्गे सति तु भिन्नः कश्चन अर्थः गम्यते। तत्रापि क्वणधातोः अप्रत्ययः विकल्पेन भवति। अतः अन्येषु अर्थेषु निपूर्वकात् क्वणधातोः अपः विकल्पः वीणार्थे प्रादिषु उपसर्गेषु उपपदभूतेषु सत्सु क्वणः अपः विकल्पः भवतु तदर्थं वीणाग्रहणम् अस्ति इति उच्यमानं वर्तते। अतः तदेव व्याख्यातरा उक्तं सोपसर्गार्थम् इति अर्थः। सम्यक्। मूले उदाह्रियते निक्वणः अपः पक्षे निक्वाणः घञः पक्षे उपधा वृद्धिः भवति खलु। तत्र क्वण शब्दार्थकः एव धातुः भवति खलु। वीणायां तु प्रक्वणः प्रक्वाणः प्रादि इत्युक्तं
प्रादिः कश्चन एकः एव दृश्यते उदाहरणे प्र इत्येव, अन्ये तु प्रायः न भवेयुः इति चिन्तयामि। यथा एकः प्र अपि प्रादिरेव खलु। प्रक्वणः प्रक्वाणः इति उच्यते। वीणायाः शब्दविशेषः इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते। तृतीयाध्यायगोचराः एवञ्च उत्तरकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।